देवताये नमः। गणाधिपो भांशशीधराच्युतो बुधस्य गुरुभार्गवसूर्यनन्दनः राहुश्च केतुः प्रभृति नवग्रह पुरवन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुताशनः धर्मो यमो वायुहरिश्चतुर्भुजः गन्धर्वयक्षोर्गसिद्धिचारणः पुरवन्तु वः पूर्णमनोरथं सदा। नलो दधी च सागरः पुरूरवां शकुन्तलयो भरतो धनञ्जयः रामत्रयः वेणुबलियुधिष्ठिरः पुरवन्तु वः पूर्णमनोरथं सदा। मनुर्मरीच भृगुदच्च नारदः पाराशरो व्यासवसिष्ठभार्गवः वाल्मीककुम्भोद्भव गर्ग गौतमः पुरवन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी वेदत्रवती च नर्मदा सा चन्द्रभागा वरुणासी नदी पुरवन्तु वः पूर्णमनोरथं सदा। रम्भा सची सरस्वती च देवकी गौरी च लक्ष्मी श्रीदितिश्च रुक्मिणी कुर्मो गजेन्द्रो रणचराचरधराः पुरवन्तु वः पूर्णमनोरथं सदा। शङ्खाश्च दुर्वा शिलपत्रचामरः मणिः प्रदीपी वररत्नकञ्चनम् सुपूर्णकुम्भः सहितो हुताशनः पुरवन्तु वः पूर्णमनोरथं सदा। तुगश्रवातद् कुरुचक्रपुष्करम् गयाविमुक्तो बदरी बटेश्वरः केदारपम्पा शरनैमिषारकम् पुरवन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदिवासमङ्गले प्रभातकाले च निशाभिषेचने धर्माय कामाय जगदितार्थाय पुरवन्तु वः पूर्णमनोरथं सदा। ॐ श्रीमनोरथाष्टकं सम्पूर्णम्।